परतत्त्वे सदा लीनो रामकृष्ण समाज्ञया यो धर्मस्थापनरतो वीरेशं तं नमाम्यहम्। वीरेशं तं नमाम्यहम्। श्री गुरुभ्यो नमः। आदिशिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यन्तां वंदे गुरु परंपरां। परमादरणीयान् आचार्यान् समुपस्थितान् विदुषश्च प्रणम्य अपवाद पदार्थ विषये भूति ग्रंथमादाय व्याख्यानम् आरभ्यते। सिद्धांत कौमुद्यां भट्टोजि दीक्षितेन परिभाषा प्रकरणे एकं संग्राहक वाक्यं निगदितं पर नित्यांतरंगापवादानाम् उत्तरोत्तरं बलीयः। अस्य संग्राहक वाक्यस्य व्याख्यान प्रसंगे टीकाकृद्भिः उदाहरणानि अपि प्रदर्शितानि। परान् नित्यं बलवत् पूर्वात् परं बलवत् भवति, परान् नित्यं बलवत् भवति, पूर्व पर नित्येभ्यः अंतरंगं बलवत् भवति, एवंच पूर्व पर नित्यांतरंगेभ्यः अपवादः बलवान् भवति इति तस्य संग्राहक वाक्यस्य अर्थः। अनेन संग्राहक वाक्येन अपवादस्य सर्वतो भावेन बलवत्वं दर्शितम् बोधितं वा, किन्तु अपवादस्य बलवत्वे हेतुस्तु नोक्तः। अपवादः कथं बलवान् भवति इति हेतुः नोक्तः। पूर्वात् परं बलवत् भवति तत्र हेतुः वर्तते विप्रतिषेधे परं कार्यम्। परान् नित्यं बलवत् भवति तत्र हेतुः वर्तते नित्यत्वम्। नित्यात् अंतरंगं बलवत् भवति तत्र शीघ्रोपस्थिति निमित्तकत्वम्। अल्पापेक्षत्वं वा हेतुः वर्तते, किन्तु अपवादशास्त्रं बलवत् भवति अंतरंगादपेक्षया अपवादशास्त्रं बलवत् भवति, तत्र हेतुः कः? हेतुः नोक्तः। अतः हेतु प्रदर्शनाय परिभाषेन्दुशेखरे नागेश भट्टैः अनुमिति रूपा परिभाषा उक्ता अंतरंगादपि अपवादो बलवान।
न्यायशास्त्रे अनुमितिः क्या अनुमितिः इत्युक्ते यथा बह्नी अनुमितिः करणीया वर्तते तर्हि अनुमितेः स्वरूपं किं भवति? पर्वतः बह्निमान्, इयमेव अनुमितिः। एवं खलु? तत्र अस्याः अनुमितेः उत्पत्त्यर्थं पंचावयव वाक्यानि प्रयुज्यते। हेतुदाहरणम्, उपनयः, निगमनम् इत्यादि किं प्रतिज्ञा इति पंचावयव वाक्यानि प्रयुज्यन्ते। अत्र अंतरंगादपि अपवादः बलवान् अस्ति। अपवादः बलवान्। बलवत्वम् अवध्यं से नित्य साकांक्षं भवति। देवदत्तः 10 वर्षीयः, यज्ञदत्तः 2 वर्षीयः, तर्हि एवंच अपरः कश्चन सोमदत्तः स 20 वर्षीयः, तर्हि देवदत्तः 2 वर्षीयः, यज्ञदत्तः 10 वर्षीयः, अथ च सोमदत्तः 20 वर्षीयः, इमे त्रयः अपि स्वस्थाः वर्तन्ते। तर्हि इदानीं यः मध्यमः वर्तते यज्ञदत्तः, स बलवान् अस्ति न वा? किन्तु किमपेक्षया स बलवान् अस्ति? देवदत्तापेक्षया, सोमदत्तापेक्षया स बलवान् नास्ति। अतः बलवत्वम् अवध्यं से नित्य साकांक्षम्। तर्हि अपवादः बलवान् भवति। किमपेक्षया अपवादः बलवान् भवति इति बोधनाय अंतरंगात् अपि अपवादः बलवान् भवति। अंतरंगापेक्षया अपवादः बलवान् भवति। अत्र अपि शब्दः वर्तते। अंतरंगात् अपि अपवादः बलवान् भवति। एवं खलु? अत्र अपि शब्दः दंडापूपिक न्याय प्रदर्शनाय वर्तते, न तु कैमूतिक न्याय प्रदर्शनाय। उभयोः न्याययोः प्रायः एकस्मिन् अर्थे एव तात्पर्यम् अवध्रियते, तात्पर्यं निश्चीयते। दंडापूपिक न्यायः, कोऽयं दंडापूपिक न्यायः? एकः दंडः वर्तते, तस्मिन् दंडे पञ्चापूपाः गुत्थिताः वर्तन्ते। एवं खलु? 1 2 3 4 5 एवं खलु? तर्हि अयं पञ्चमः अपूपः गुत्थितः अस्ति चेत् प्रथमः दण्डेन गुत्थितः वर्तते, तर्हि प्रथमः अपूपः दण्डेन गुत्थितः अस्ति न वा? पञ्चमः अपूपः 1 2 3 अत्र पश्यन्तु, एकः दण्डः अत्र वर्तते, तत्र पञ्च अपूपाः सन्ति। प्रथमः, द्वितीयः, तृतीयः, चतुर्थः, पञ्चमः, एवं दण्डः वर्तते। एकः दण्डः अस्ति लम्बायमानः, अत्र पञ्चापूपाः। प्रथमः अपूपः, द्वितीयः अपूपः, तृतीयः अपूपः, चतुर्थः अपूपः, पंचमः अपूपः। तर्हि अयम् अपूपः दण्डेन छिन्नश्चेत् प्रथमः अपूपः दण्डेन छिन्नः अस्ति न वा? अस्ति। तर्हि
यदि पंचमः अपूपः दंडेन छिन्नश्चेत् प्रथमः अपि अपूपः दंडेन छिन्नः वर्तते इति कथनाय दंडापूपिक न्यायस्य उपयोगः। कैमुतिक न्यायस्य कुत्र उपयोगः? कैमुतिक न्याय किम उत इत्युक्ते भवतां कश्चन सखा वर्तते, तस्य भवत्सु महान् स्नेहः अस्ति। मार्गे स यदा आगच्छन् आसीत् तदा भवन्तः अकथयन् यत् मम कृते पैरासिटामोल औषधद्वयम् आनीयम्। ततः पूर्वं कदाचित् 5 दिवसेभ्यः प्राक् भवतां कृते सः 10,000 चिकित्सालये व्ययीकृतवान् अस्ति। वस्तुतः सः भवताम् आरोग्यं कामयति। सः विस्मृतवान्। तदा भवान् कथयति, स आगत द्रव्यस्य व्ययो मा भूत्, तदर्थं भवान् औषधं न आनीतवान् अस्ति। पितः सन् स कथयति यत् भवतां कृते अहं 10,000 व्ययीकृतवान्, किमउत रूप्यकद्वयं व्ययीकर्तुं न शक्नोमि। अर्थात शक्नोम्येव, अहं विस्मृतवान् अस्मि, एतदर्थम् अहं पैरासिटामोल औषधद्वयं न आनीतवान्। अथवा कश्चन जो वेट उठाने वाला होता है उसको क्या कहते हैं? हाँ, कश्चन लिफ्टर वर्तते, स 40 केजी परिमितं भारम् उत्थापयितुं समर्थः। तदा उत्तम महोदयेन आशंकितं 10 केजी परिमितं भारम् अयम् उत्थापयितुं न शक्नोति। अपरेण मित्रेण उक्तं, वो 40 केजी परिमितं भारम् उत्थापयितुं शक्नोति, किमउत 10 केजी परिमितं भारं सः उत्थापयितुं न शक्नोति। अर्थात शक्नोत्येव, एवं खलु? तर्हि अत्र पश्यन्तु, तर्हि कैमुतिक न्यायस्यापि अत्रापि प्रवृत्तिः, दण्डापूपिक न्यायस्यापि अत्रापि प्रवृत्तिः। अयम अपवादः अंतरंगात् बलवान् वर्तते। तर्हि परनित्याभ्याम अपेक्षया अंतरंगम बलवद् अस्ति न वा? अस्ति खलु? तर्हि अंतरंगापेक्षया यः बलवान् वर्तते सः अंतरंगापेक्षया, अत्र तृतीय स्थाने पश्यन्तु अंतरंगम वर्तते। तर्हि यदि तृतीयः अपूपः दण्डेन छिन्नश्चेत् प्रथमः द्वितीयः दण्डेन छिन्नः भवितुमर्हति न वा? अर्हति। तर्हि अंतरंगापेक्षया यदि अपवादः बलवान् वर्तते चेत् परनित्यापेक्षया अपवादः बलवान् भवितुमर्हति न वा? तर्हि दण्डापूपिक न्यायेन परनित्यापेक्षयापि अपवादः बलवान् भवितुम् अर्हति इति अपि शब्दः दण्डापूपिक न्याय प्रदर्शनाय अत्र प्रयुक्तः इति वक्तुं शक्यते। इदानीं तृतीय स्थानापन्नः अंतरंगः, अंतरंगापेक्षया यदि अपवादः बलवान् अस्ति, किमउत परनित्यापेक्षया अंतरंगः बलवान् न भवितुमर्हति? भवितुमर्हति। तर्हि कैमुतिक न्याय द्योतनाय अपि शब्दस्य प्रयोगः भवितुम् अर्हति।
तदा प्रश्नः भवताम् अत्रत्यः अपि शब्दः अंतरंगात् अपि अपवादो बलवान् अत्रत्यः अपि शब्दः कैमूतिक न्याय प्रदर्शनाय द्योतनाय प्रयुक्तः अथवा दण्डापूपिक न्याय द्योतनाय इति प्रश्नः स्यात्। यतोहि उभयोः न्याययोः प्रकृतस्थले संचारः कर्तुं शक्यते, विरोधः न प्रतिभाति। प्रतिभाति वा? तर्हि कस्य न्यायस्य अत्र अपि शब्दः अपि शब्देन दण्डापूपिक न्याय उभयोः परनित्ययोः समुच्चयः कार्यः। समुच्चय बोधकः कश्चन शब्दः नास्ति। यदा अपि शब्दः प्रयुज्यते तदा दण्डापूपिक न्यायस्य प्रवृत्तिः भवति, तदा एव समुचितार्थयोः बोधः। कुत्र? अंतरंगादपि अंतरंगानपि विधिन् बहिरंगो लुग्बाधते। तत्रापि परिभाषायाम् अपि शब्दः प्रयुक्तः। अंतरंगान् अपि विधीन् बहिरंगो लुग्बाधते, तत्रापि अपि शब्दः प्रयुक्तः वर्तते। तर्हि तत्रापि अपि शब्देन परनित्ययोः संग्रहः, परादीनां संग्रहः करणीयः वर्तते, सिद्धान्ते भवति च। तर्हि यत्र यत्र अपि शब्दः वर्तते तत्र सर्वत्रापि अयं प्रश्नः उदेत्येव यत् अपि शब्दः दण्डापूपिक न्याय द्योतनाय प्रयुक्तः अथवा कैमूतिक न्याय द्योतनाय एवं खलु। तर्हि उच्यते यत् एवं यत्र समुचित पदार्थस्य संग्रहः करणीयः अपि शब्दः प्रयुक्तः वर्तते, तत्र टेक्निक अस्ति, बोधयामि। दण्डापूपिक न्यायस्य द्योतनायैव अपि शब्दः प्रयुक्तः वर्तते, कैमूतिक न्यायस्य द्योतनाय न। आपाततः उभयोः न्याययोः एकः अर्थः प्रतिभाति, किन्तु उभयोः न्याययोः कश्चन विशेषः वर्तते। दण्डापूपिक न्यायस्य यत्र प्रवृत्तिः तत्र अनेन न्यायेन बोधितस्य अर्थस्य निषेधः न भवति। अर्थात अनेन न्यायेन यः अर्थः स्वार्थः बुद्धः भवति, बोधितः भवति, सः अर्थः तद्वदेव तिष्ठति। यथा दण्डापूपिक न्यायेन यदि तृतीय स्थानापन्नः दण्डेन छिन्नश्चेत् प्रथमः अपि दण्डेन छिन्नः वर्तते, एवं खलु। यत्र कैमूतिक न्यायस्य प्रवृत्तिः तर्हि किम उत एताभ्यां शब्दाभ्यां अनन्तरं बोधितस्य अर्थस्य स्वार्थे तात्पर्यं न भवति, अपितु तस्य निषेधे तात्पर्यं भवति। उदाहरणम् अहं वदामि। अरे मैं 10,000 खर्च कर सकता था, तो क्या 2 रुपया नहीं खर्च कर सकता था? अहम 10,000 व्ययीकर्तुं शक्नोमि, किमउत रूप्यकद्वयं व्ययीकर्तुं न शक्नोमि। इदानीं किमउत इति शब्दानन्तरं रूप्यकद्वयं व्ययीकर्तुं न शक्नोमि इति वाक्यं वर्तते। किम अत्र कैमुतिक न्यायस्य प्रवृत्तिः जाता। यः 10,000 रूप्यकं व्ययीकृतवान् अस्ति, सः स्वस्य सख्युः कृते रूप्यकद्वयं व्ययीकर्तुं न शक्नोति। शक्नोति, तर्हि न शक्नोति इति न, अपितु अवश्यं शक्नोति। तर्हि किम उत इति शब्दानन्तरं रूप्यकद्वयं व्ययीकर्तुं न शक्नोति इति वाक्यं वर्तते। अनेन वाक्येन बोधितः अर्थः रूप्यकद्वयं व्ययीकर्तुं सः समर्थः नास्ति। अयम् अर्थः एव प्रतीयते, अथवा रूप्यकद्वयं व्ययीकर्तुं सः समर्थः नास्ति इति न, अपितु अवश्यं समर्थः भवति। तर्हि कैमुतिक न्यायस्य यत्र प्रवृत्तिर्भवति तत्र स्वार्थस्य निषेधः अवगम्यते,
स्वार्थे तात्पर्यं न अवध्रियते एवं खलु। तर्हि अत्र नित्यापेक्षया यदि कैमुतिक न्याय प्रदर्शनाय अपि शब्दः प्रयुक्तः स्यात् तर्हि किं स्यात्? नित्यापेक्षया अंतरंगम अंतरंगापेक्षया अपवादः बलवान्। किमुत पराद्यपेक्षया अंतरंगः अपवादः न, अर्थात पराद्यपेक्षया अंतरंगः अपवादः आवश्यं वर्तते इति अयम् अर्थः अभिप्रेतः अस्ति। किन्तु कैमुतिक न्यायस्य यदि प्रवृत्ति स्यात् तदा प्रकृतस्थले पराद्यपेक्षया अंतरंगः अपवादः बलवान् इत्यर्थस्य निषेधः कैमुतिक न्यायेन प्रदर्शितः स्यात्। यथा उदाहरणं ददामि, यत्र अपि शब्दः वर्तते कैमुतिक न्यायस्य च प्रवृत्तिः अस्ति। दोषाः वाच्या गुरोरपि, शास्त्रीयम् इदं वाक्यं वर्तते, दोषाः वाच्याः गुरोरपि। अत्र अपि शब्दः दण्डापूपिक न्याय प्रदर्शनाय न प्रयुक्तः वर्तते, अपितु कैमुतिक न्याय प्रदर्शनाय। कैमुतिक न्यायस्य संचारः यत्र भवति तत्र स्वार्थस्य निषेधः एव अवध्रियते। अर्थात गुरोरपि दोषाः वाच्या न, अन्येषां सर्वेषां दोषाः वाच्याः, गुरोस्तु दोषाः न वाच्याः इति। गुरोः दोषाः न वाच्याः किमर्थम्? गुरोरपि दोषाः वाच्या गुरोरपि। अत्र अपि शब्दः दण्डापूपिक न्याय प्रदर्शनाय न प्रयुक्तः वर्तते, अपितु कैमुतिक न्याय प्रदर्शनाय प्रयुक्तः वर्तते। तेन गुरोः दोषाः न वाच्याः इति स्वार्थ निषेधे एव अस्य वाक्यस्य अनेन न्यायेन तात्पर्यम् अवसीयते। एवं खलु। तत् वदामि। इदानीं गुरोः दोषः न वाच्यः अस्मिन् अर्थे एव कुतः तात्पर्यम् अस्ति? गुरुभिन्नस्य यथा दोषाः वाच्याः तद्वत् गुरोः अपि दोषाः वाच्याः इति दण्डापूपिक न्यायस्य एव अत्र प्रवृत्तिः स्यात् तर्हि उच्यते, यदि दण्डापूपिक न्याय प्रदर्शनाय अपि शब्दः प्रयुक्तः स्यात् तदा गुरोः अपि दोषाः वाच्याः अयम् अर्थः लभ्येत। तथा सति छात्रत्व भंगापत्तिः। छात्रः कः? स्मर्यतां सिद्धान्त कौमुदी। क्षत्रादिभ्योऽणः क्षत्रं शीलम् अस्य इति क्षात्रः। क्षत्रं नाम किं? गुरोः दोषाविष्करणं क्षत्रम् इति मूले एव सिद्धान्त कौमुद्यां लिखितमस्ति। गुरोः दोषाच्छादनम् एवं खलु आचार्य। गुरोः दोषाच्छादनं छत्रम्। छत्रम् इत्युक्ते गुरोः दोषाच्छादनं छत्रं शीलम् अस्य असौ छात्रः। यदि कश्चन छात्रः गुरोः दोषान् वदति, यदि गुरौ कश्चन दोषः वर्तते तं दोषं यदि न आच्छादयति तदा सः छात्रपदवाच्यः न वर्तते। कदाचित् स्टूडेंट भवेत् किन्तु छात्रस्तु नास्ति सः। एवं खलु। अतः दोषाः वाच्या गुरोरपि अत्र अपि शब्दः छात्रत्व भंगापत्या दण्डापूपिक न्याय प्रदर्शनाय न वर्तते, अपितु कैमुतिक न्याय प्रदर्शनाय। तदा
दोषाः वाच्या गुरोः अनेन वाक्येन यः बुध्यमानः अर्थः तस्य निषेधः भवति। अर्थात गुरोः दोषाः न वाच्याः एवं खलु। तर्हि कैमुतिक न्यायेन न्यायस्य यत्र संचारः तत्र किमउत गुरोः अपि दोषाः वाच्याः अनेन वाक्येन बोधितस्य अर्थस्य निषेधः पर्यवसन्नः स्यात् एवं खलु। अंतरंगादपि अपवादः बलवान्। अत्र यदि अपि शब्दः कैमुतिक न्याय प्रदर्शनाय प्रयुक्तः स्यात् तथा सति अंतरंगादपि अपवादः बलवान्। अंतरंगात् अपवादः बलवान् किमउत परादीन अपि अपवादः बलवान्। तर्हि परादीन अपि अपवादः, परादीन इत्युक्ते पर नित्याभ्याम अपेक्षया अपवादः बलवान्। तर्हि इदानीं पर नित्यापेक्षया अपवादः बलवान् अनेन वाक्येन बोधितस्य स्वार्थस्य निषेधः प्रसज्येत। अर्थात परापेक्षया नित्यापेक्षया च अपवादस्य बलवत्वं न स्यात्। तस्मात् अपि शब्दः दण्डापूपिक न्याय द्योतनाय अत्र प्रयुक्तः वर्तते, न तु कैमुतिक न्याय द्योतनाय। सर्वत्र एवं यत्र समुच्चयः चिकीर्षितः। द्वितीयम् उदाहरणम् अंतरंगान अपि विधीन् बहिरंगो लुग् बाधते। अत्रापि अपि शब्देन कस्य संग्रहः चिकीर्षितः वर्तते? परादीना। तर्हि अत्रापि अपि शब्दः कैमुतिक न्याय प्रदर्शनाय प्रयुक्तः वर्तते अथवा दण्डापूपिक न्याय प्रदर्शनाय? दण्डापूपिक न्याय प्रदर्शनाय। यत्र समुच्चयः चिकीर्षितः तत्र दण्डापूपिक न्याय प्रदर्शनाय अपि शब्दः प्रयुक्तः वर्तते। एवमेव खलु। तर्हि अन्यत्रापि सत्यं तथा आयाति, किंतु यत्र कैमुतिक न्यायस्य प्रवृत्तिः तत्र मया किं दर्शितं? स्वार्थे अत्रापि प्रवृत्तिः कारयितुं शक्यते। अत्रापि यथा यत्र अपि शब्दः भवति तत्र कैमुतिक न्यायस्यापि प्रवृत्तिः अथ च दण्डापूपिक न्यायस्यापि। दोषाः वाच्या गुरोरपि अत्रापि अपि शब्दः वर्तते। अत्र कैमुतिक न्यायस्य प्रवृत्तिः तथा सति स्वार्थस्य निषेधः यत्र अभीष्टः स्यात् तत्र कैमुतिक न्यायस्य प्रवृत्तिः। गुरोः दोषाः न वाच्याः। गुरु संबंधी दोष कर्मक कथनस्य निषेधः यदि चिकीर्षितश्चेत् कैमुतिक न्यायस्य प्रवृत्तिः। अत्र पराद्यपेक्षया बलवत् अपवाद शास्त्रम् इत्यस्य अर्थस्य यदि निषेधः चिकीर्षितः स्यात् तदा कैमुतिक न्यायस्य अत्र प्रवृत्तिः कर्तुं शक्यते, किन्तु सः अर्थः निषेधः अत्र न चिकीर्षितः अस्ति। अतः कैमुतिक न्याय द्योतनाय अपि शब्दः न प्रयुक्तः। अवगतम्? सामान्यतः यदि एवम् उच्यते अंतरंगात् अपवादः बलवान् किमुत पराद्यपेक्षया, यतोहि नित्तर अन्तो परो अंतरंग अपवादानाम् उत्तरोत्तरं किम उत्पराद्यपेक्षया तत्रापि कैमुतिक न्यायः अस्ति एव। कैमुतिक न्यायः वर्तते, किन्तु यत्र यदा कैमुतिक न्यायस्य प्रवृत्तिः क्रियते तदा तस्य स्वार्थे तात्पर्यं न भवति, निषेधे तात्पर्यं भवति। तथा यथा दोषाः वाच्या गुरोरपि, गुरोः अपि दोषाः वाच्या, अन्येषां दोषाः वाच्या किमउत गुरोः अपि दोषाः वाच्या। तर्हि एतेन किं प्रतिभाति? शब्दाक्षरैः किं प्रतिभाति? गुरोः अपि दोषाः वाच्या। किन्तु कैमुतिक न्यायस्य यदा संचारः तदा तस्मिन् अर्थे
गुरु संबंधी दोष कथने अर्थे अस्य वाक्यस्य तात्पर्यं न अवसीयते, निषेधे एव। तर्हि अत्रापि किमौत् पराद्यपेक्षया अपवादः बलवान् इति शब्दाक्षरैः पराद्यपेक्षया अपवादस्य बलवत्वं बोधितं वर्तते, किन्तु कैमुतिक न्यायस्य प्रवृत्ति स्यात् तदा स्वार्थे तस्य तात्पर्यं नास्ति। किमउत् पराद्यपेक्षया अपवादः बलवान् इत्यस्य स्वार्थे तात्पर्यं न वर्तते, अपितु स्वार्थ निषेधे एव तात्पर्यं वर्तते। तस्मात् अत्र कैमुतिक न्यायस्य प्रवृत्तिः न अभिप्रेता अस्ति। कैमुतिक न्यायस्य यत्र यत्र प्रवृत्तिः तत्र स्वार्थ निषेध एव पर्यवसन्नः भवति। कुतः ज्ञायते स्वार्थ निषेधे एव पर्यवसन्नं भवति तत्र? तदेव गुरोः तदेव स्वार्थ निषेध एव पर्यवसन्नः इत्यस्य प्रश्नस्य तात्पर्यं कुत्र भवति? यत्र अपि शब्दः वर्तते तत्र कैमुतिक न्याय द्योतनाय अपि शब्दः प्रयुक्तः अथवा दण्डापूपिक न्याय द्योतनाय इति प्रश्ने तात्पर्यं भवति खलु। दोषाः वाच्या गुरोरपि, अत्र अपि शब्दः यदि दण्डापूपिक न्याय प्रदर्शनाय प्रयुक्तः स्यात् तथा सति छात्रत्वभङ्गापत्तिः इति हेतुः दत्तः खलु। अतः अपि शब्दः दण्डापूपिक न्याय प्रदर्शनाय दोषाः वाच्या गुरोरपि इति वाक्येन कृतो वर्तते, अपितु कैमुतिक न्याय द्योतनाय तथा सति गुरु संबंधी दोष कथनस्य निषेध एव अनेन वाक्येन अवगम्यते। इदानीं छात्रत्वं न भग्नम् अपितु छात्रत्वं सुरक्षितमस्ति। मम प्रश्नः अस्ति, कैमुतिक न्यायः प्रवृत्तः भवति चेत् निषेधे एव तात्पर्यम् इति कुतः ज्ञायते? एवमेव तस्य न्यायस्य तथा स्वभावः। यत्र क्वचित् वाक्ये यदि सत्यं तथा वदामश्चेत् निषेधे एव तात्पर्यं न भवति। यत्र न यथा दोषाः वाच्या गुरोरपि अत्र कैमुतिक न्यायस्य प्रवृत्तिः। किमुत इति यदि अन्ते योजयामि तर्हि भविष्यति गुरोः अपि दोषाः वक्तव्याः किमुत साधारणानां, नाम साधारणानां दोषाः तु अवश्यं वक्तव्याः, तर्हि तत्र तु निषेधे तात्पर्यं नास्ति। न निषेधे तात्पर्यं नास्ति। इदानीं गुरोः यदि दोषाः उच्यन्ते तदा छात्रत्वं भग्नं स्यात्, दण्डापूपन्यायः तत्र नागच्छति। तर्हि कः न्यायः आयाति? तथैव नियमेन कः आचार्य कः न्यायः आयाति? कैमुतिक न्यायः। कैमुतिक न्यायः आयाति चेत् छात्रत्व भङ्गापत्तिवारणाय तस्य वाक्यस्य कुत्र तात्पर्यं? स्वार्थे तात्पर्यं, स्वार्थ निषेधे वा तात्पर्यं अवसीयते? कुत्र वदन्तु? स्वार्थ निषेध निषेध। तर्हि किमागतं? कैमुतिक न्यायस्य यत्र प्रवृत्तिः तत्र स्वार्थ निषेधे एव तात्पर्यम् अवसीयते। अवगतम्? उपविश्य वदतु। विपरीत लक्षण यथा भवति, नाम उपकृतम् अपकृतम् इति भवति खलु, तद्वद् अत्रापि एवं सर्वदा नाम निषेधे एव पर्यवसानम् इति अनुक्त्वा एवं कदाचित् निषेधवाक्ये नाम विधिरूपे विधिपरकतया तत्र अवसानं भवति। एवं इदानीं निषेध एव अनेन वाक्य कैमुतिक न्यायस्य यदा प्रवृत्तिः तदा प्रतियोगी न विधेयः अपितु निषेध एव विधेयः भवति इति वक्तुं शक्यते। तत्र न क्लेशः, किन्तु निषेधे एव तात्पर्यम् अवधीर्यते, तस्य प्रतियोगिनः विधाने तात्पर्यं न अवधीर्यते। यत्र यत्र अपि शब्दः समुच्चयार्थकः वर्तते तत्र सर्वत्रापि ईदृश्येव गतिः। भवतां पार्श्वे पुस्तकमस्ति खलु, अत्र अपि शब्दः अस्ति खलु, इदम् अहम् अपूर्वं न वदामि, अंतरंगान अपि विधीन् बहिरंगो लुब्बाधते, इयं परिभाषा अस्ति खलु। निसारयन्तु। अतः अहम् अपूर्वं न वदामि, केवलं भवतां व्युत्पत्तिवर्धनाय शास्त्रे यल्लिखितमस्ति तदेव स्मारयितुम् अत्रापि मया व्याख्यानं कृतम्। इतः परादि, अत्र अपि शब्दः अस्ति, तर्हि टीकाकृद्भिः परादि संग्रहाय इति उक्तम्।
अत्र भूत्याम् अपि न परादिसंग्रहः इति अपि अत्र दण्डापूपिकन्यायद्योतनार्थः न तु कैमुतिकन्यायद्योतनार्थः इति भावः। कैमुतिकन्याये हि अन्यार्थे तात्पर्यं पर्यवसीयते, स्वार्थे निषेधस्य भवति। यथा दोषावाच्या गुरोरपि इत्यत्र गुरोरस्तु दोषाः नैव वाच्या तथा सति छात्रत्वभङ्गापत्तेः, किन्तु अन्येषां सर्वेषामपि वाच्या इत्यर्थः। दण्डापूपिकन्यायेन तु केसरिणमपि हन्यात् इत्यादौ केसरी हन्त्रित्वम् अन्येषामपि सत्त्वानां च हन्त्रित्वं लभ्यते। लक्ष्य प्राप्तौ यदि केसरी आयाति तदा केसरिणमपि हन्यात्। अन्ये यदि सत्त्वाः सत्त्वजन्तवः आयान्ति तर्हि तान् जन्तूनपि हन्यात् इति उदाहरणं वर्तते। तर्हि यत्र समुच्चयः अपेक्षितः तत्र दण्डापूपिकन्यायस्य प्रवृत्तिः, यत्र समुच्चयः न अपेक्षितः तत्र कैमुतिकन्यायस्य प्रवृत्तिः इति तत्त्वप्रकाशिका टीकाकृद्भिः अयम् अंशः उद्घाटितः। अन्तरङ्गात् अपि अपवादः बलवान्, अत्रापि अपि शब्दः वर्तते। तर्हि एवं सर्वत्र भवन्तः चिन्तयन्तु, यत्र अपि शब्दः वर्तते तत्र सर्वत्रापि यथा ज्ञानद्वयादपि अनुमितिः, पक्षधर्मता ज्ञानमस्ति, व्याप्ति ज्ञानं वर्तते। तर्हि मीमांसकानां वेदान्तीनां नये च यत्र पक्षधर्मता ज्ञानमस्ति, व्याप्ति ज्ञानं वर्तते, परामर्शः अस्ति, तत्र परामर्शस्य कारणत्वम् अनुमितिं प्रति न स्वीक्रियते, अपितु पक्षधर्मता व्याप्ति ज्ञानाभ्यामेव अनुमितिः। तर्हि तत्रापि अपशब्दः वर्तते खलु। पक्षधर्मता व्याप्ति ज्ञानादपि अनुमितिः, अत्रापि अपशब्दः दण्डापूपिकन्याय द्योतनायैव प्रयुक्तः वर्तते, न तु कैमुतिकन्याय द्योतनाय। कुतः? अत्रापि प्रश्नः स्यात् उत्तम महोदयानां, कुतः? तर्हि यत्र पक्षधर्मता ज्ञानम्, अब इतः पूर्वं किञ्चित् ज्ञानद्वयादेव अनुमितिः इति मूले एवकारः मुक्तावलीकारेण प्रयुक्तः। तस्य व्याख्यानं दिनकरभट्टाचार्यैः दिनकर्यां ज्ञानद्वयादपि अनुमितिः इति व्याख्यानं कृतं वर्तते। रामरुद्र्याम् इदानीम् एवकारः अप्यर्थकः इति कुतः? तर्हि शाब्दपरामर्शस्थले मीमांसकैः वेदान्तिभिश्च अनुमितिः स्वीक्रियते। शाब्दपरामर्शस्थले इत्यस्य कः आशयः? सामान्यतया अनुमिति कदा भवति? प्रथमं पक्षधर्मता ज्ञानं, द्वितीयं स्मरणात्मकं व्याप्ति ज्ञानं, तदनन्तरं परामर्शः, चतुर्थक्षणे अनुमितिः, एवं खलु। तर्हि यत्र पक्षधर्मता ज्ञानमस्ति, स्मरणात्मकं व्याप्ति ज्ञानमस्ति, परामर्शः वर्तते, तत्र मीमांसकैः वेदान्तिभिश्च परामर्शस्य कारणत्वं नाङ्गीक्रियते। तत्र पक्षधर्मता ज्ञान व्याप्ति ज्ञानाभ्यामेव अनुमितिः। किन्तु एतादृशं स्थलम् एकं वर्तते यत्र पक्षधर्मता ज्ञानं नास्ति, स्मरणात्मकं व्याप्ति ज्ञानं नास्ति। अहं केवलं शब्दं वदामि, वह्नि व्याप्य धूमवान् पर्वतः, शाब्द परामर्शः जातः, शब्दजन्यः परामर्शः जातः, तदा पर्वतो वह्निमान् इति अनुमितिः सर्वानुभव सिद्धा। एतादृश स्थले तु पक्षधर्मता ज्ञानम् एव नास्ति, व्याप्ति ज्ञानमपि न वर्तते, स्मरणात्मकं केवलं परामर्शः वर्तते, अनुमितिः भवति। अतः शाब्द परामर्श स्थले अनुमितेः जायमानत्वात् तादृश स्थले अनुमितिं प्रति परामर्शस्यापि कारणत्वम् अभिष्टं वर्तते। तस्मात् अपि न
अत्र ज्ञानद्वयादपि अपि शब्देन यथा पक्षधर्मता ज्ञानम व्याप्ति ज्ञानम अनुमितिम जनयति तद्वत् शाब्द परामर्श स्थले शाब्द परामर्शः अपि अनुमितिम जनयति। अयम् अर्थः अपि प्रेतः वर्तते। यदि अत्रापि दण्डापूपिक न्यायस्य प्रवृत्तिः न स्यात् तथा सति अनुमितिं प्रति परामर्शस्य शाब्द परामर्श स्थले अनुमितिं प्रति परामर्शस्य कारणत्वं सिद्धं न स्यात्। एवमेव यत्र स्मरणात्मकं परामर्शः वर्तते, स्मरणात्मकः परामर्शः, परामर्शस्य स्मरणं जातं, पक्षधर्मता ज्ञानं नास्ति यतो हि परामर्श इत्युक्ते ज्ञानं खलु, परामर्शः इत्युक्ते ज्ञानं, तस्य अनुव्यवसायः जातः, ज्ञानस्य ज्ञानं जातं, तदानीम् अनुमितिः भवितुमर्हति खलु। तादृशस्थले तु पक्षधर्मता ज्ञानं नास्ति, व्याप्ति ज्ञानं न वर्तते, परामर्शः अस्ति। यथा शाब्द परामर्श स्थले तद्वत् स्मरणात्मक परामर्श स्थले परामर्शस्य स्मरणं जातं, तदा अनुमितिः भवितुमर्हति। तर्हि तादृशस्थले मीमांसकैः नैयायिकैश्च मीमांसकैः वेदान्तिभिश्च शाब्द परामर्शजन्य अनुमितिं प्रति परामर्शस्य कारणत्वम् अंगीक्रियते। अतएव दिनकर्याम् एवकारः अप्यर्थकः, तेन दण्डापूपिक न्यायस्य सञ्चारः कर्तुं शक्यते। एवमेव सर्वत्रापि स्वरित्या एवमेव यत्र अपि शब्दः समुच्चयार्थकः वर्तते, अपि शब्देन यदि कस्यचित् समुच्चयः अपेक्षितः भवति, यदि कश्चन ऐड करणीयः स्यात् तदा तत्र दण्डापूपिक न्यायस्यैव प्रवृत्तिः कार्या। समुच्चये यदि तात्पर्यं वर्तते पूर्वतः, ऐड इत्युक्ते यस्य उल्लेखः वर्तते तदपेक्षया अपरः कश्चित् प्लस करणीयः, तदा कैमुतिक न्यायस्य प्रवृत्तिः न कार्या, अपितु दण्डापूपिक न्याय। सर्वत्र काव्ये, अन्यस्मिन् वाक्ये, महाभाष्य वाक्ये अथवा अन्यत्र सिद्धांत कौमुद्याः व्याख्याने एवं सर्वत्रापि इयं व्युत्पत्ति योज्यता। अतएव अत्र मया अपि शब्द विषये एवं उक्तं भवतां व्युत्पत्ति वर्धनाय। सः पाठः कुत्र लिखितः तर्हि अंतरंगान् अपि विधिन् बहिरंगो लुग्बाधते इत्यस्याः परिभाषायाः व्याख्यानं, व्याख्यानम् इत्युक्ते प्रामाणिकं व्याख्यानं वर्तते, तत्त्वप्रकाशिका नामकं प्रामाणिकं व्याख्यानमस्ति। तत्र मुकाटे शास्त्रीचरणैः दण्डापूपिक न्यायस्य कैमुतिक न्यायस्य प्रवृत्तौ किं वैलक्षण्यम् इति सम्यक्तया उपपादितं वर्तते। तर्हि अंतरंगादपि अपवादः बलवान्। अत्र अपि शब्दः दण्डापूपिक न्याय द्योतनाय न तु कैमुतिक न्याय द्योतनाय। अवगतम्? इदानीम् अनुमितिः जाता, अपवादः बलवान्, हेतुः नोक्तः, अत्रापि हेतुः नोक्तः वर्तते। तर्हि भूत्याम् अनुमान प्रयोगः दर्शितः, अपवादः बलवान् अपवादत्वात्। अत्र तस्यैव नीचैः अस्ति, अपवादः बलवान् अपवादत्वात् इति नीचे अयम् अनुमान प्रयोगः, अपवादः बलवान् अपवादत्वात् इति अनुमान प्रयोगः। भवतां प्रश्नः स्यात् यत् नागेशभट्टेन हेतुः किमर्थं नोक्तः इति एकः प्रश्नः। तदनन्तरं द्वितीयः प्रश्नः स्यात् यत् अपवादः बलवान् अपवादत्वात्, अत्र पक्षः वर्तते अपवादः, साध्यमस्ति बलवत्वं, हेतुः वर्तते अपवादत्वम्, एवं खलु। पक्ष यदि अपवादः वर्तते चेत् पक्षतावच्छेदकम् अपवादत्वम्, हेतुः तर्हि पक्षतावच्छेदक हेतोः ऐक्यापत्तिः इति दोषः। अयं द्वितीयः दोषः। तत्र
अपवादः बलवान् इति अंतरंगादपि अपवादः बलवान्। अत्र नागेशभट्टेन हेतुः किमर्थं नोक्तः वर्तते? यदि हेतुः नोक्तः तर्हि भूतिकारेण कथम अवगतम अपवादत्वमेव हेतुः? अन्यः अपि हेतुः भवितुमर्हति खलु? भवतां प्रश्नः स्यात् अन्यः कः हेतुः भवितुमर्हति? अस्ति अस्ति अत्र भूत्यां हेतुतया कस्य उपादानं कृतम्? अपवादत्वं हेतुः वर्तते। मूले हेतोः उपादानं नास्ति। भूतिकारेण यदा अनुमान प्रयोगः कृतः तत्र अपवादत्वं हेतुः। यथा अपवादत्वं बलवत्व व्यभिचारी न वर्तते तद्वत् अन्यः अपि हेतुः बलवत्व अव्यभिचारी भवितुमर्हति। तदप्राप्ति योग्ये अचारितार्थ्य अथवा अचरितार्थत्व सामान्य उत्सर्ग शास्त्रा प्राप्ति स्थले अचरितार्थत्व इति अग्रे मूलकारस्यैव अभिप्रेतम्। तदप्राप्ति योग्ये अचारितार्थ्यमेव एतस्य बाधकत्वे बीजम्। बीजम् इत्युक्ते हेतुः। तर्हि अपवादः बलवान्, तदप्राप्ति योग्ये अचारितार्थ्यात् अयं हेतुः यदि प्रयुज्यते तर्हि यथा अपवादत्वं बलवत्व अव्यभिचारी भवति तदवत् तदप्राप्ति योग्ये अचारितार्थ्यम् अयमपि हेतुः बलवत्व अव्यभिचारी भवितुमर्हति, नूनं भवत्येव। अतएव बीजम् इति अस्ति। बीजम् इत्युक्ते हेतुः इति अग्रे मूलीकृता स्वयमेव व्याख्यास्यते। तर्हि अयं हेतुः किमर्थं न भूतिकारेण उपात्तः? द्वितीयः हेतुः प्रतिबद्धावकाशत्वम्। अपवादः बलवान् प्रतिबद्धावकाशत्वात्। प्रतिबद्धावकाशत्वम् अपि बलवत्वस्य अव्यभिचारी। यस्य अवकाशः सर्वथा प्रतिबद्धः स यस्य अवकाशः सर्वथा प्रतिबद्धः स बलवान भवति। मरता क्या नहीं करता। अपवाद विषय एकाम अहम लघ्वीं कथां श्रावयामि। काश्यां राम यत्न शुक्ल गुरुचरणाः श्रावयन्तः आसन्। एक बहुत जिम करता था पहलवान। तो वो सब दिन व्यायाम करता था और बगल में दूध रख देता था। धीरे धीरे अंगेठी पे दूध गर्म होते रहता था और जब व्यायाम करके पसीना वगैरह पोंछ ले तो बैठ करके 2 लीटर दूध पी करके प्रसन्न हो जाता था। बीच में कुछ दिन के बाद एक बिल्ली घुसी। इधर जो है वो दंड बैठकी कर रहा था, तब तक बिल्ली आकर के दूध चट कर गई। अभी पसीना वगैरह पोंछ करके आया, अरे दूध नहीं है, सब खत्म। बड़ा गुस्सा आया, देखा दूध कौन पी गया। देखा बिल्ली दौड़ी, भगी बिल्ली, मारने के लिए किया, बिल्ली भग गई। कैसे अपवाद होता है ध्यान में रखिए। बच्चों को अपवाद सरलतया बताने के लिए ये परंपरा से ये कथा प्राप्त है। ये केवल आपके मनोविनोद के लिए ये कथा नहीं है। देखिए कैसे अपवाद होता। दूसरे रोज सोचा कि अरे 2 लीटर दूध बिल्ली चट कर गई, आज आएगी बिल्ली को छोड़ूंगा नहीं। गेट बंद कर दिया। व्यायाम कम कर रहा था, दूध पे ज्यादा ध्यान था। जैसे बिल्ली दूध पीने के लिए गई, दौड़ाया मारने के लिए। क्रोध पहले से था। खिड़की से बिल्ली निकल गई, भग गई बिल्ली। उसका क्रोध शांत नहीं हुआ। दूसरे रोज केवल मेन गेट खुला छोड़ा, सारा खिड़की जो है, जितने बिल्ली के चारितार्थ का जितना मार्ग था सबको
बंद कर दिया, मेन गेट केवल खुला। बिल्ली आई तो पहले बिल्ली को मारने के लिए नहीं दौड़ा, जाकर के मेन गेट बंद कर दिया, और सारे गेट तो बंद ही था। अगर भागती तो बिल्ली किस गेट से, तब बिल्ली को मारने के लिए दौड़ाया। बिल्ली जो है उस खिड़की के पास भागी, वहां पर भी उसका अवकाश प्रतिबद्ध है। इस खिड़की पर भागने के लिए बनी, यहां पर भी इसका अवकाश, मेन गेट पर भागने के लिए दौड़ी, वहां पर भी उसका अवकाश प्रतिबद्ध। वो सर्वथा प्रतिबद्धावकाश बिल्ली हो गई, बिडाल हो गया। अब कोई रास्ता नहीं, तो अब क्या था, उसको सोचा कि अब नहीं, अब सोचा कि अब मरता क्या नहीं करता। आया पहलवान जो है मारने के लिए, बिल्ली लपकी और अपने नाखून से उसका आंख मुंह जो है नोच ली। अरे आंख जब नोची तब लगा छटपटाने, अरे बचाओ बचाओ, लोग केवाड़ी तोड़ के आए, उसको पहलवान को बचाने के लिए ले गए। बिल्ली जो है निकल करके, तो बिल्ली प्रथम दिन जो है अटैक नहीं की थी, क्यों, उसका अवकाश जो है था भगने का। इसी तरह सूत्र जो है विडाल स्थानापन्न है, उसके लक्ष्य जो है वो द्वार है, और पहलवान जो है वो सामान्य सूत्र है। अब ये बिल्ली यानी अपवाद भूत जो शास्त्र है वो विडाल स्थानापन्न है। जिस जिस लक्ष्य में गया, सामान्यतया गुण का अपवाद वृद्धि, वृद्धि के जितने लक्ष्य थे, देवैश्वर्यम, गंगौघः, कृष्णैकत्वम, ये समझ लीजिए इतने सारे स्थल थे। अब जहां जहां जो है ये वृद्धि विधान करने के लिए गया, वहां सभी जगह गुण जो है उसके अवकाश को प्रतिबद्ध कर दिया। जब प्रतिबद्ध कर दिया तो ये जितने उसके द्वार थे, द्वार माने लक्ष्य, सभी आद्गुण ने रोक दिया था, प्रतिबद्ध कर दिया था। इसलिए वृद्धि रेची ये शास्त्र आद्गुण, इस शास्त्र का अपवाद होता है, क्योंकि आद्गुण इस शास्त्र के अप्राप्ति योग्य स्थल में वो कहीं पर भी चरितार्थ नहीं है। एक जगह यदि कहीं भी चरितार्थ हो जाए, यत्र कुत्रापि चारितार्थ्यम यदि एकस्मिन् स्थले अपि भवति तदा अपवादत्व न भवति। यदि एकत्र कश्चन विधि चरितार्थश्चेत् स विधि अपवादः न भवति। अहम उदाहरणं वक्ष्यामि। आद्गुणः इकोयणचि इति शास्त्रं वर्तते। सामान्यतया एवं अस्माकं मनसि भवति, यत्र अकस्सवर्णे दीर्घः इत्यस्य शास्त्रस्य प्राप्तिः तत्र सर्वत्रापि आद्गुणः इकोयणचि इति शास्त्रस्य अन्यतर शास्त्रस्य प्राप्तिः अस्ति। कुत्र अत्र आद्गुणः इत्यस्य अस्ति न वा? उ अत्रैव इको अकस्सवर्णे दीर्घ इत्यस्य स्थलानि इमानि एव स्युः। अत्र आद्गुणः इत्यस्य प्राप्तिः अस्ति न वा? उ इत्यत्र अत्र इकोयणचि इत्यस्य प्राप्तिः अस्ति न वा? रि अत्र इकोयणचि इत्यस्य प्राप्तिः अस्ति न वा? रि अत्र इकोयणचि इत्यस्य प्राप्तिः अस्ति न वा? तर्हि अकस्सवर्णे दीर्घः इति शास्त्रस्य यत्र यत्र प्राप्तिः तत्र सर्वत्रापि आद्गुणः इकोयणचि इति अन्यतर शास्त्रस्य प्राप्तिः अस्ति खलु। अतः अकस्सवर्णे दीर्घः अधः शास्त्रम् अन्यतर शास्त्रस्य अपवादः स्यात्। एवं बाधकस्तु भवति किंतु अपवादः न भवति। यतोहि एकत्र, केवलम एकत्र एतत् शास्त्रद्वयस्य अप्राप्ति योग्य स्थले
अकस्सवर्णे दीर्घः इति सूत्रं चरितार्थं वर्तते। केवलम् एकत्रैव। कुत्र? आतीत्। अत्र इट इति इति सूत्रेण सकारलोपः एवं खलु। अत्र अकस्सवर्णे दीर्घः इति सूत्रेण सवर्ण दीर्घः करणीयः वर्तते, किन्तु सिजलोपः असिद्धः भवति। अतः सिजलोपः एकादेशे सिद्धो वाच्यः। अधः वार्तिकं प्रवर्तते। तर्हि एकादेश कर्तव्यतायां सिजलोपः सिद्धः भवति। एकादेशः इत्युक्ते पूर्वस्य पर एकः पूर्वपरयोः इत्यस्य अधिकारे यः आदेशः सः एकादेशः। तर्हि अत्र पश्यन्तु, अकस्सवर्णे दीर्घः इदं शास्त्रं पूर्वपरयो एकः पूर्वपरयोः इत्यस्य अधिकारे पठितः वर्तते। आद्गुणः इदमपि शास्त्रम् एकः पूर्वपरयोः इत्यस्य अधिकारे शास्त्रं पठितमस्ति। अत्र यदि अकस्सवर्णे दीर्घः इति शास्त्रस्य प्रवृत्तिस्थले सर्वत्र आद्गुणः इको यणचि इति अन्यतर शास्त्रस्य प्रवृत्तिः, तर्हि अन्यतर मध्ये अत्र कस्य शास्त्रस्य प्रवृत्तिः वक्तुं शक्येत? आद्गुणः इत्यस्य तु नास्ति, इको यणचि इत्यस्य। किन्तु इको यणचि इत्यस्य प्रवृत्तिवेलायां इको यणचि इति शास्त्रेण विधीयमानः यणादेशः एकादेशः नास्ति। अतः सिजलोपः असिद्धः भवति। आद्गुणः इत्यस्य तु अत्र प्राप्तिरेव नास्ति। एवञ्च आद्गुणः इको यणचि इति अन्यतर शास्त्रस्य अप्रवृत्तिस्थले अकस्सवर्णे दीर्घः इति सूत्रं चरितार्थम् अस्ति न वा? अस्ति खलु। अतः अत्र अकस्सवर्णे दीर्घः इदं शास्त्रम् आद्गुणः इको यणचि इति शास्त्रस्य अपवादः भवितुं नार्हति। एकत्र उभयोः शास्त्रयोः अप्राप्तियोग्यस्थले इदं शास्त्रं चरितार्थं वर्तते। अतः तृतीय बाध बीजस्य उदाहरण प्रसंगे भूत्याम् अत्र अपवादत्वात् बाधकत्वं तु नेष्टम्, अपितु परत्वात् बाधकत्वम्। दैत्य अरिः इत्यत्र आद्गुणः इति शास्त्रं प्रबाध्य अकस्सवर्णे दीर्घः इति शास्त्रं प्रवर्तते। बाधकत्वे परत्वमेव हेतुः अस्ति, अपवादत्वं न वर्तते। अतः शास्त्र आद्गुणः इको यणचि इति शास्त्रद्वयं बाधित्वा अकस्सवर्णे दीर्घः इत्यस्य प्रवृत्तिः भवति, किन्तु परत्वात्, यतोहि अपवादत्वं न संभवति। यतोहि एकस्मिन् स्थले आतीत् इत्यत्र आद्गुणः इको यणचि इत्यस्य अप्राप्तियोग्य स्थले अकस्सवर्णे दीर्घः अयं विधिः चरितार्थः अस्ति। तस्मात् तदप्राप्तियोग्ये अचारितार्थ्यमपि बलवत्वे हेतुः भवितुमर्हति। तर्हि अत्र अपवादत्वमेव हेतुतया भूतिकृता। उपन्यस्तं कुतः? नागेशभट्टस्य कः हेतुः अभिप्रेतः एवं इति मूलप्रश्नः आसीत्। अत्र उच्यते तदप्राप्तियोगे अचारितार्थ्यम् अथवा प्रतिबद्धावकाशत्वं हेतुतया बलवत्व साधक हेतुतया नागेशभट्टस्य न अभिप्रेतः वर्तते। कुतः? इदानीं यदि अनुमितिः अपवादः बलवान्, इयम् अनुमितिः यदि करणीया चेत् अपवादः बलवान्, इयं या बुद्धि वर्तते सा विशिष्ट वैशिष्ट्यावगाहि बुद्धि वर्तते। तर्हि विशिष्ट वैशिष्ट्यावगाहि बुद्धिं प्रति विशेषणतावच्छेदक ज्ञानं कारणम्।
अथवा यत्किंचित प्रकारक यत्किंचित धार्मिक ज्ञानम प्रति धर्मितावच्छेदक ज्ञानम कारणम। यदि बलवत्व प्रकारक अपवाद धार्मिक बुद्धि करणीया चेत धर्मितावच्छेदकम वर्तते अपवादत्वम तस्य ज्ञानम आवश्यकम। तर्हि धर्मितावच्छेदकतया तदेव पक्षतावच्छेदक इति उच्यते। पक्षतावच्छेदकतया अपवादत्व ज्ञानम आवश्यकम वर्तते, अन्यथा विशिष्ट वैशिष्ट्यावगाही बुद्धि न स्यात्। तदप्राप्ति योग्ये आचारितार्थ्यस्य हेतुत्वेपि अपवादत्व ज्ञानम आदौ विशिष्ट वैशिष्ट्यावगाही बुद्धि निर्माय बुद्धि साधनाय अपवादत्व ज्ञानम आवश्यकम भवेदेव। अन्यथा पक्षे पक्षतावच्छेदकस्य अभावात् अत्र हेत्वाभासः भासत्वम् आपद्येत। यदि पक्षे पक्षतावच्छेदकं न भवति तदा हेत्वाभासः पंचहेत्वाभासः सन्ति खलु, अनुमितिः भवितुं नार्हति। काञ्चनमय पर्वतः वह्निमान्, काञ्चनमयत्वं यत् पक्षतावच्छेदकमस्ति तत् पर्वते नास्ति। अतः पक्षासिद्धि रूपः हेत्वाभासः भवति खलु। यदि अपवादत्वम् अपवादे न ज्ञातं स्यात् तर्हि अत्रापि पक्षासिद्धि रूपः हेत्वाभासः प्रसज्येत, तथा सति अनुमितिः न स्यात्। अतः यस्य कस्यापि हेतुत्वं चिकीर्षितं भवतु किंतु अपवादत्व ज्ञानं तु अनुमितेः पूर्वम् आवश्यकम्। एवं खलु। यदि आप अपवादत्व ज्ञानम् आवश्यकम् अस्ति चेत् अपवादत्वमेव हेतुः। पक्षतावच्छेदकतया यत् अपवादत्वं ज्ञातं तदेव अपवादत्वं हेतुः भवतु। अतः अत्र अपवादत्वमेव हेतुः वर्तते इति तात्पर्यम् अवगतम्। तदा एव भूत्याम् अपवादः बलवान् अपवादत्वात् इति अनुमान प्रयोगः दर्शितः। इदानीं भवतां प्रश्नः, अत्र यदि अपवादत्वमेव हेतुः वर्तते चेत् पक्षतावच्छेदकमपि अपवादत्वं हेतुः अपि अपवादत्वम्। एवं खलु। तर्हि पक्षतावच्छेदक हेतोः ऐक्यापत्तिः। पक्षतावच्छेदक हेतोः ऐक्ये कः दोषः? ईश्वर सिद्धौ दिनकर्यां क्षित्यंकुरादिकं कर्तृजन्यं कार्यत्वात्। अत्र क्षित्यंकुरादिकं कर्तृजन्यम अर्थात जन्यम सकर्तृकम जन्यत्वात्। जन्यम सकर्तृकम जन्यत्वात्। अत्र जन्यत्वं पक्षतावच्छेदकं जन्यत्वं हेतुः। तदा पक्षतावच्छेदक हेतोः ऐक्ये कः दोषः? तर्हि राम रुद्री ग्रंथे उपनय वाक्यात् शाब्दबोधः न स्यात् इति दोषः दत्तः। उपनय वाक्यम् इत्युक्ते परामर्शः। उपनय वाक्यम् इत्युक्ते यदा पक्षतावच्छेदक हेतोः ऐक्यं भवति तदा उपनय वाक्यात् शाब्दबोधः न भवति। कुतः इति चेत् यथा घटो घटः इत्यस्मात् वाक्यात् कुतः न शाब्दबोधः? यतोहि विरूपोपस्थित पदार्थयोरेव अभेदान्वयः अस्ति खलु। यत्र अभेदान्वयः चिकीर्षितः तत्र उद्देश्यतावच्छेदक यदि अभेदेन उद्देश्य विधेय भावः वर्तते चेत् उद्देश्यतावच्छेदक विधेययोः भेदः कारणम्। अभेद संसर्गक बोधं प्रति उद्देश्यतावच्छेदक विधेययोः भेदः कारणम्। यत्र भेद संबंधेन उद्देश्य विधेय भावः वर्तते तत्र
यत्र अभेद संबंधेन उद्देश्य विधेयः भावः अस्ति तत्र उद्देश्य विधेययोः भेदः कारणम्। एक ददामि। यथा नीलो घटः, अत्र यदि घटम् उद्दिश्य अभेदेन, नीलः अभेदः इत्युक्ते तादात्म्येन आचार्यः, नीलः यदि विधीयते तदा अभेद संबंधेन अत्र उद्देश्य विधेयः भावः वर्तते, अतः उद्देश्य विधेययोः भेदः कारणम्। उद्देश्यं वर्तते घटः, विधेयः वर्तते तादात्म्येन नीलघटः, उभयोः भेदः अस्ति। तस्मात् यत्र अभेद संबंधेन उद्देश्य विधेय भावः तादृश स्थले यदि अभेदान्वय बोधः करणीयश्चेत् उद्देश्य विधेययोः भेदः कारणम्। किं आचार्य अत्यन्तम् अभेदः न वर्तते खलु? यदा अत्यन्तम् अभेदः तदापि अभेदान्वयः न भवति, अत्यन्तं भेदः तदापि अभेदान्वयः न भवति। अत्यन्तम् अभेदः घटो घटः इत्यत्र तस्य भेदेन उद्देश्य विधेययोः भेदः कारणम् इत्युक्ते उद्देश्य विधेययोः विरूपोपस्थितिः अस्ति, तदा अभेदान्वय बोधः भवति। अत्र तात्पर्यम्। अतएव अग्रे मूले विरूपोपस्थित पदार्थयोरेव अभेदान्वय बोधः इति अस्ति खलु। तर्हि यत्र अत्यन्तम् अभेदः तत्रापि अभेदान्वय बोधः न भवति। घटो घटः अत्यन्तम् अभेदः अस्ति, अतः अभेदान्वय बोधः न भवति। यत्र अत्यन्तं भेदः घटः पटः, अत्रापि अभेदान्वय बोधः न भवति। अपितु ईषद् भेदः वर्तते, ईषद् अभेदः। यथा वैयाकरणानान्वये तादात्म्यं नाम भेद सहिष्णु रभेदः अस्ति खलु। तद्भिन्नत्वे सति तदभेदेन प्रतीयमानत्वम् अस्ति खलु वैयाकरणानां तादात्म्यं। तादृशस्थले एव अभेदान्वय बोधः इतरेषाम् अभिमतः वर्तते। तर्हि यत्र अभेदः इत्युक्ते तादात्म्यम्, अभेदः इत्युक्ते तादात्म्यम्, तादात्म्यम् इत्युक्ते भेद सहिष्णुरभेदः। अत्यन्ता भेदोऽपि नास्ति, अत्यन्तं भेदः अपि नास्ति। तर्हि यत्र अत्यन्ता भेदः अत्यन्त भेदश्च न भवति तादृशस्थले एव अभेदान्वय बोधः। एवं खलु। तर्हि नीलो घटः इत्यत्र अत्यन्तम् अभेदः न वर्तते, घटो घटः इतिवत्। अत्यन्तम् अभेदः इत्यस्य अत्र विरूपोपस्थितिः अस्ति। घटो घटः इत्यत्र विरूपोपस्थितिः न वर्तते, स्वरूपोपस्थितिः एव अस्ति। यदा घटम् उद्दिश्य नीलत्वं विधीयते तदा उद्देश्यतावच्छेदक विधेययोः भेदः कारणम्। तर्हि उद्देश्यतावच्छेदकं भवति घटत्वं, विधेयः भवति नीलत्वं, नीलत्व घटत्वयोर्मध्ये भेदः वर्तते इति उभयोः उदाहरणम्। अत्र अपवादम् उद्दिश्य यदि पक्षधर्मता ज्ञानं करणीयं खलु अनुमित्यर्थं, तदा किं वक्तव्यं? पक्षः हेतुमान्, पक्षधर्मता ज्ञान पक्षः हेतुमान्। तर्हि पक्षम् उद्दिश्य अपवादत्वं विधेयं खलु। तर्हि अत्र परामर्शस्थलेपि परामर्शे किं भवति? बह्निमान् पर्वतो बह्निमान् धूमात् अस्मिन् स्थले परामर्शः कः? साध्य व्याप्य हेतुमान् पक्षः। अत्र साध्यं वर्तते बलवत्वं, साध्यमस्ति प्रकृतस्थले बलवत्। तर्हि अत्र परामर्शः कः स्यात्? बलवत्व व्याप्य अपवादत्ववान् अपवादः। अपवादम् उद्दिश्य अपवादत्वं विधेयं परामर्शे। तर्हि अत्र यः अपवादत्ववान् अस्ति स एव पक्षः खलु। तर्हि पक्षेन साकम् अपवादत्ववतः कीदृशः अन्वयः अभिमतः?
अभेदान्वय। बलवत्व व्याप्य अपवादत्ववान अपवादः, अपवादत्ववान अपवादः, अपवादत्ववान अयमपि शब्दः प्रथमान्तः वर्तते, अपवादः इत्यपि शब्दः प्रथमान्तः वर्तते। अत्र अभेदान्वय बोधः अभिमतः न वा? अभिमतः। तर्हि अत्रापि यदि अपवादम् उद्दिश्य अपवादत्वं विधीयते भेदेन, तदा उद्देश्यतावच्छेदक विधेययोः भेदः कारणतया उपयुज्येत। अत्र उद्देश्यतावच्छेदकं किमस्ति? अपवादत्वम्। विधेयः वर्तते अपवादत्वं, तयोः भेदः नास्ति इति कृत्वा अभेदान्वयः न स्यात्। ईश्वर सिद्धानुमान प्रसंगे जन्यत्वं जन्यत्वम् उद्देश्यतावच्छेदकम् अस्ति, जन्यत्वं विधेयः अपि वर्तते जन्यत्वम्, अतः जन्यं सकर्तृकं जन्यत्वात् इति अनुमान प्रयोगे उद्देश्यतावच्छेदक हेतोः ऐक्ये उपनय वाक्यात् शाब्दबोधः न स्यात्। अत्रापि उद्देश्यतावच्छेदकम् अपवादत्वं, विधेयः वर्तते हेतुः अपवादत्वम्, उद्देश्यतावच्छेदक विधेययोः ऐक्ये परामर्शात्मकात् वाक्यात् शाब्दबोधस्य अनुपपत्ति स्यात्। तत्र यः दोषः सः दोषः अत्रापि दातुं शक्यते। अतः अत्र दोष परिहारः कथं करणीयः? तर्हि तत्र यत् समाधानं तत् समाधानम् अत्रापि दातुं शक्यते। रामरुद्री ग्रंथे विधेयांसे अधिकावगाहि स्थले नवीनैः नैयायिकैः अभेदान्वय बोधः अंगीक्रियते। यथा घटम् उद्दिश्य यदि नीलघटः अभेदेन विधीयते, तदा अत्र उद्देश्यतावच्छेदकं वर्तते घटत्वं, विधेयः अपि घटत्वं वर्तते, किंतु विधेयांसे नीलत्वम् अधिकतया भासते। घटो घटः इत्यत्र शाब्दबोधस्तु न भवति, किंतु घटः नीलघटः, दण्डः रक्तदण्डः, दण्डवान् रक्तदण्डवान्, एतादृशस्थलेषु यत्र विधेयांसे किंचित् अधिकम् अवगाहते तादृशस्थले व्युत्पत्तिवादे भट्टाचार्यैः अभेदान्वय बोधः स्वीकृतो वर्तते इति भवन्तः जानन्ति, एवं खलु? अत्रापि पक्षतावच्छेदक हेतोः ऐक्येपि विधेयं यद् वर्तते अपवादत्वं तदंसे अधिकं भासते। किम अधिकं भासते? साध्य व्याप्यत्वम्। उपनय वाक्ये विधेयांसे अपवादत्वे साध्य व्याप्यत्वम् अधिकं भासते। अपवादत्वम् उद्देश्यतावच्छेदकं वर्तते, अपवादत्वं विधेयं वर्तते, किंतु विधेयांसे अपवादत्वे बलवत्व व्याप्यत्वम् अधिकं भासते न वा? अतः विधेय यथा घटांसे यदा भेदेन घटः विधीयते घटमुद्दिश्य, तदा विधेयांसे नीलत्वम् अधिकं भासते। अतः घटमुद्दिश्य यदि अभेदेन नीलघटः विधीयते, तदा घटः नीलघटः इत्यस्मात् वाक्यात् अभेदान्वय बोधः भवति। तद्वत् अत्र अपवादम् उद्दिश्य यदि अपवादत्वं भेद संबंधेन विधीयते, तदा विधेयांसे अपवादत्वे बलवत्व व्याप्यत्वम् अधिकं भासते। भासते न वा? अतः विधेयांसे अधिकावगाहि स्थले नवीनैः तार्किकैः अभेदान्वय बोधः
अंगीक्रियते। तस्मात् उपनय वाक्यात् अभेद संसर्गक शाब्द बोधस्य अनुपपत्तिः पक्षतावच्छेदक हेतोः ऐक्ये दातुं न शक्यते। अतएव बहुत्र व्याकरण ग्रंथेषु पक्षतावच्छेदक हेतोः ऐक्येपि अनुमितिः स्वीकृता वर्तते। परान्नित्यं बलवत् इति परिभाषा अस्ति खलु। न ज्ञायते। परापेक्षया नित्यस्य बलवत्वं भवति न वा? भवति खलु। परापेक्षया नित्यस्य बलवत्वं भवति न वा? तुदति इति उदाहरणं भवद्भिः ज्ञायते खलु। तर्हि नित्यं पक्षीकृत्य बलवत्वं साधितं, हेतुः नित्यत्वम् एव। तर्हि अत्रापि पक्षतावच्छेदक हेतोः ऐक्येपि अनुमितिः अंगीकृता वर्तते। पूर्वात् परं बलवत्, पुनः प्रसंग विज्ञानात् सिद्धं सकृद्गतौ विप्रतिषेधे यद्बाधितं तद्बाधितम् एव इति परिभाषायाः पूर्वं पूर्वात् परं बलवत्, अत्र परशास्त्रम् उद्दिश्य बलवत्वं साधितमस्ति। हेतुः परत्वात् इति हेतुः वर्तते। तर्हि परम् उद्दिश्य बलवत्वं यदि साध्यते, हेतुः कः अस्ति? परत्वम्। अत्रापि पक्षतावच्छेदक हेतोः ऐक्यमस्ति, तथापि अनुमिति रूपा परिभाषा अंगीकृता वर्तते। अतः नागेश भट्ट भट्टोज दीक्षितादीनां प्राग ये आचार्याः आसन् तदानीं पक्षतावच्छेदक हेतोः ऐक्यं न दृश्यते प्रायः। यतोहि प्राचीनैः पक्षतावच्छेदक हेतोः ऐक्ये उपनय वाक्यात् शाब्दबोधः न भवति इति अमुं दोषं प्राचीनाः मन्यन्ते। किन्तु गदाधर भट्टाचार्याणां समकालीनाः यावन्तः आचार्याः बभूवुः तेषां ग्रन्थे तु पक्षतावच्छेदक हेतोः ऐक्येपि उपनय वाक्यात् अभेद संसर्गक शाब्दबोधस्य जायमानत्वात् पक्षतावच्छेदक हेतोः ऐक्येपि दोषः न भवति। अतएव बहुत्र एवं एवं पक्षतावच्छेदक हेतोः ऐक्येपि अनुमितिः स्वीकृता वर्तते। किं किं सिद्ध साधन दोषः कदा? यदा अनुमितेः पूर्वं यदि पक्षे साध्यं सिद्धं स्यात् तदा सिद्ध साधनं वक्तुं शक्यते। अत्र पक्षः वर्तते अपवादः, साध्यमस्ति बलवत्वं। तर्हि यावत् पर्यन्तम् अपवादे अपवादत्वं न बोधितं भवति। अपवाद इत्युक्ते अपवादत्वेन अभिमतं शास्त्रम्। यावत् पर्यन्तम् अपवादत्वेन अभिमते शास्त्रे अपवादत्वम् अर्थात् तदप्राप्ति योग्ये आचारितार्थ्य रूपम् अपवादत्वं न ज्ञायते तावत् पर्यन्तं तस्य बलवत्वं न भवति। अकस्सवर्णे दीर्घ इत्यत्र दर्शितं खलु। अकस्सवर्णे दीर्घ इति शास्त्रस्य बलवत्वे अपवादत्वं न प्रयोजकम् अपितु परत्वं प्रयोजकम् अस्ति। तस्मात् यदि अनुमितेः प्राक् पक्षे साध्यं यदि सिद्धं भवति तदा सिद्ध साधन। अनुमितेः प्राक् यदि पक्षे हेतुः न सिद्धः चेत् हेत्वाभासः दोषः। अतः पक्षधर्मता ज्ञान संपादनाय पक्षे अनुमितेः प्राक् सिद्धिः हेतोः सिद्धिः सत्वम् अपेक्षितम्। पक्षे यदि हेतुः न स्यात् तदा हेत्वाभासः प्रसज्येत। पक्षैकदेशेऽपि हेतुः न स्यात् तदा हेत्वाभासः। अतः अनुमितेः प्राक् पक्षे यदि हेतुः भवति तर्हि हेतोः सत्वं न दोषावहम्
अपितु अनुमितिं प्रति अनुकूलताम् एव साधयति पक्षे हेतोः सत्त्वम्, अतः सिद्ध साधनं नास्ति। न एक ज्ञान विषयत्वात् इत्युक्ते इदानीम् अपवादत्वे बलवत्वं बलवत्व व्याप्यत्वं च प्रकारतया भासते। अपवादत्व व्याप्य बलवत्व व्याप्य अपवादः इत्यस्य अर्थः कः भवति? बलवत्वनिष्ठ व्याप्तिनिष्ठ प्रकारता निरूपित विशेष्यतावत् अपवादत्वम्। बन्ही व्याप्यः धूमः इत्यस्य अर्थः कः? बन्ही निष्ठाया व्याप्ति तादृश व्याप्तिनिष्ठ प्रकारता निरूपित विशेष्यतावान् धूमः एवं खलु। तद्वत् अत्रापि बलवत्व व्याप्य अपवादत्वम् अस्ति खलु। तर्हि अत्र एकं ज्ञानं नास्ति, एकसम्बन्धी ज्ञानम् इति वक्तुं न शक्यते। अत्र बलवत्वम् अथ च बलवत्वनिष्ठाया व्याप्ति वर्तते, सा प्रकारतया हेत्वं से भासते। प्रकारतावच्छेदकतया बलवत्वं भासते, प्रकारतया च व्याप्तिः भासते। व्याप्तिनिष्ठ बलवत्वनिष्ठ व्याप्तिनिष्ठ प्रकारता निरूपित विशेष्यतावान् विशेष्यतावत् अपवादत्वम्। अयमेव परिष्कारः भवति खलु। यतोहि व्याप्यत्वं कुत्र अस्ति? हेतु। साध्य व्याप्यत्वं कुत्र अस्ति? तर्हि साध्यस्य या व्याप्तिः सा व्याप्ति एव प्रकारतया हेतौ भासते। साध्य की व्याप्ति हेतु में है, एवं खलु। तर्हि अत्र साध्यं प्रकारतावच्छेदकतया भासते, साध्यनिष्ठा व्याप्ति च साक्षात् प्रकारतया भासते, तावदेव। इदम् एकं समूहालंबनात्मकं ज्ञानं नास्ति, अपितु साध्यनिष्ठ व्याप्तिनिष्ठ प्रकारता साध्यनिष्ठा या व्याप्ति तन्निष्ठ प्रकारता निरूपित विशेष्यतावत् अपवादत्वम्। अयमेव अर्थः बुध्यते। तस्मात् सिद्ध साधनं वक्तुं न शक्यते। किंच नव्यानान्नये यदि साध्यं पूर्वतः सिद्धमपि भवति किंतु शिशाधैसा यदि स्यात् तदानुमितिः भवत्येव खलु। अतः नव्यानान्नये संदिग्ध साध्यवान् पक्षः न वर्तते, अपितु शिशाधैसा वीरः विशिष्ट सिद्ध्य भावः पक्षता वर्तते। अतः साध्यम यदि पूर्वतः सिद्धमपि यतोहि अत्रापि बलवत्वं लोकन्यायेन सिद्धं वर्तते। लोके दृश्यते, भूति ग्रंथे एव लोके दृश्यते सति विरोधे बलीयसा दुर्बलः बाध्यते। लोके दृश्यते सति विरोधे बलीयसा दुर्बलः बाध्यते। तर्हि यदि विरोधः भवति चेत् यः बलवान् अस्ति सः दुर्बलं बाधते खलु। तर्हि दुर्बलापेक्षया बलवती बाधकत्वं लोके दृष्टं न वा? दृष्टमेव। तद्वत् अत्रापि यदि द्वयोः सूत्रयोः विरोधः भवति तर्हि यः यत् सूत्रं बलवत् वर्तते तत् दुर्बलं सूत्रं प्रबाध्य लोकन्यायेन प्रवर्त्येत। अतः अत्र विपरीत शंका कर्तुं न शक्यते। यत्र अनुमान प्रयोगः तत्र यदि विपरीत शंका क्रियते चेत् व्याप्तिभंगः भवति। पर्वतो वह्निमान् अस्याम् अनुमितौ विपरीत शंका इत्युक्ते हेतुः अस्तु साध्यं मास्तु।
धूमः अस्तु बह्निः मास्तु तदा तत्र विपरीत शंका निरासाय अनुकूल तर्कः दीयते। विपरीत शंका निरासाय अनुकूल तर्कः दीयते। यावत् पर्यन्तं तस्याः शंकायाः निवृत्तिः न भवति तावत् पर्यन्तं अनुकूल तर्कः दातव्यः। यः अनुमितिं न स्वीकर्तुम् इच्छति स किं वदति, धूमः अस्तु बह्निः मास्तु। तदा नैयायिकः अनुकूल तर्कं दद्यात्, यदि धूमः बह्निः व्यभिचारी स्यात् तर्हि बह्निजन्यः न स्यात्। एवं खलु? तदा पुनः स शंकां कर्तुं शक्नुयात्। बह्निजन्यः इदानीं बह्नेः धूमः अव्यभिचारी स्यात् किन्तु बह्निजन्यः न स्यात्। बह्निजन्यः मास्तु बह्नेः अव्यभिचारी अस्तु इति पुनः शंकां कर्तुं शक्नोति। तदा नैयायिकः कुपितः सन् उसके घर में आंगन में बड़ा सा तृण वगैरह घास वगैरह लेकर के आग लगा दिया और कहा कि चलो सुबह इधर जो है बेलूर मठ के उधर गंगा जी के पार से घुमा करके लाते हैं। घुमाया, इधर छोटे नैयायिकों को लगाया था कि लगाना जो है तगड़ा वाला। उठा धुआं, अरे मैया मेरा तो घर जल गया। नैयायिक पकड़ा हाथ, कहा धूमः अस्तु बह्निः मास्तु। यह शंकिता वर्तते स इदानीं वदति, यदि धूमः बह्निः व्यभिचारी स्यात् तर्हि धूम बह्निजन्यः न स्यात्। तदा स नैयायिकः वदति, बह्नेः अव्यभिचारी धूमः भवतु बह्निजन्यो मास्तु। तदा स कथयति, एवं नास्ति, धूमः बह्निजन्य एव। मम गृहे अग्निः प्रज्वलति, अग्नेः शमनम् अपेक्षते, अतः शीघ्रं चलतु। तर्हि इदानीं तस्याः शंकायाः, शंकितुः शंकायाः समाप्तिः जाता। तर्हि यावत् पर्यन्तं शंका न निवर्तते तावत् पर्यन्तं अनुकूल तर्कः दातव्यः। यावत् शंका निवर्तकः इति अस्ति मुक्तावल्या। तर्हि अत्रापि विपरीत शंका कर्तुं शक्यते। विपरीत शंका इत्युक्ते अपवादत्वम् अस्तु बलवत्वं मास्तु इति विपरीत शंका। अपवादत्वम् अस्तु, यथा तत्र बह्निमान् धूमात् इत्यत्र विपरीत शंका इत्युक्ते धूमः अस्तु बह्निः मास्तु। अत्रापि अपवादत्वम् अस्तु बलवत्वं मास्तु। तदा अनुकूल तर्कः दातव्यः। अपवादत्वं बलवत्व व्यभिचारी स्यात् तर्हि बलवत्व प्रयोजकः न स्यात्। अपवादत्वं यदि बलवत्व व्यभिचारी स्यात् तर्हि बलवत्व प्रयोजकः न स्यात्। दृश्यते हि लोके सति विरोधे बलीयसा दुर्बलः बाध्यते। अतः अत्र अनुकूल तर्कस्य सत्वात् विपरीत शंका कर्तुं न शक्यते। तस्मात् अत्र विपरीत शंकापि नास्ति। पक्षतावच्छेदक हेतोः ऐक्ये उपनय वाक्यात् अभेद संसर्गक शाब्द बोधस्य अनुपपत्तिः अपि नास्ति। किंतु पक्षतया प्रविष्टः यः अपवाद पदार्थः सः अपवाद पदार्थः एतावत् पर्यन्तं न अधिगतः वर्तते। कोऽयम् अपवाद पदार्थः इति। अतः पक्ष ज्ञानार्थम
पक्षतावच्छेदक ज्ञानार्थम अपवादत्व ज्ञानम अपेक्षते, किंतु इदानीं धर्मी ज्ञानार्थम अपवाद पदार्थः अपेक्षते। अतः कोयम अपवाद पदार्थः इति तत्र अपवाद पदार्थम आह। घटकत्वं सप्तम्यर्थः। संग्राहक वाक्य घटकम, संग्राहक वाक्यम वर्तते परनित्यांतरंगापवादानां उत्तरोत्तरं बलीयः इति संग्राहक वाक्यम। तच्छब्देन संग्राहक वाक्यम परामृश्यते। घटकत्वं सप्तम्यर्थः। अतः संग्राहक वाक्य घटकम अपवाद पदार्थम आह। येन न प्राप्ते यो विधि आरभ्यते सतस्य बाधको भवति। ऑनलाइन माध्यमेन अपि संयुक्ताः सन्ति किम्? हाँ सन्ति। ऑनलाइन माध्यमेन ये आचार्याः विद्वांसः संयुक्ताः वर्तन्ते, कृपया पृच्छन्तु किमपि। तदा एव अस्माकं सर्वेषां लाभः स्यात्। भवन्तः केवलं शृण्वन्ति चेत् मम सन्तोषः न जायते। भवन्तः अवगच्छन्तः सन्ति? ऑनलाइन माध्यमेन ये आचार्याः विद्वांसः वर्तन्ते, कृपया वदन्तु, भवन्तः अवगच्छन्तः सन्ति? आं महोदय। हाँ, अस्तु, धन्यवादः। यदि काचित् शंका स्यात् तर्हि कृपया निवेद्यन्ते। अवश्यम् अहं प्रष्टव्यः। तर्हि तत्र अपवाद पदार्थम आह। तच्छब्देन संग्राहक वाक्यम परामृश्यते। घटकत्वं सप्तम्यर्थः। तर्हि तत् इत्युक्ते संग्राहक वाक्य सप्तम्यर्थः घटकत्वं। संग्राहक वाक्य घटकम अपवाद पदार्थम आह। वयम अपवाद पदार्थ। तर्हि येन न प्राप्ते यो विधिः आरभ्यते सः अपवादः। येन न प्राप्ते यो विधि आरभ्यते सः, एतावत् पर्यन्तम् अपवाद पदार्थः। तस्य बाधको भवति। तस्य इत्युक्ते उत्सर्गस्य बाधको भवति। तर्हि अपवाद पदार्थ बोधनाय कियान् अंशः प्रदत्तः वर्तते? येन न प्राप्ते यो विधिः आरभ्यते सः विधिः अपवादः। एवं सः अपवादः उत्सर्गस्य बाधको भवति इति सामान्यतः अर्थः। इदानीं शब्दार्थ विचारः क्रियते। येन इत्यत्र कर्तरि तृतीया विभक्तिः वर्तते। यत् कर्तृक इत्यस्य येन इत्यस्य अर्थः। इदानीं येन न प्राप्ते, प्राप्त इत्यत्र भावे नपुंसके भावे अक्तः इति शास्त्रेण भावे अर्थे अक्त प्रत्ययः। प्राप्तम इत्युक्ते, उत्तम जी, प्राप्तम इत्युक्ते प्राप्तिः। प्राप्तम इत्यस्य अर्थः प्राप्तिः, यतो हि भावे अक्त प्रत्ययः वर्तते। तर्हि न प्राप्तम इति अप्राप्तम नए तत्पुरुष समासः। तदनन्तरं पुनः निषेधार्थकेन न शब्देन सुप्सुपा इति सूत्रेण समासः। न अप्राप्तम इति नाप्राप्तम, अथवा ञकारोपलक्षित न शब्देन इत्युक्ते नए शब्देन यदि समासः चिकीर्षितश्चेत् कृशोदरादित्वात् नयः नस्य लोपाभावः कल्पनीयः।
इदानीं तर्हि द्विधा समासः। यथा निषेधार्थकः नये शब्दः वर्तते, न य नये शब्दः, तद्वदेव न शब्दः अपि वर्तते, तस्य अर्थः निषेधः। तर्हि यदि अनेन ददातु, धन्यवादः। न अप्राप्तम, अत्र केन समासः? निषेधार्थकेन नया समासः। तदा प्रिशोदरादीनि यथोपदिष्टम्। अत्र प्रिशोदरादित्वात् न प्राप्तम इत्यत्र नयः नकारस्य लोपाभावः कल्पनीयः। अत्र यकारः इत्संज्ञकः वर्तते। इदानीं यत्र यकारः इत्संज्ञकः नास्ति तादृशः अपि नयार्थ समानार्थकः न शब्दः वर्तते। नैकधा, न एकधा, नैकधा, अत्र नैकधा, अत्र नलोपः न प्राप्तः। कुतः? नलोपो नयः इति सूत्रेण नयः नस्यैव लोपः विधीयते। अयं तु नकारः नयपदबोध्यः नास्ति, अतः एतत् घटकस्य नकारस्य लोपः न प्राप्तः। तर्हि अस्मिन् पक्षे प्रिशोद यदा नयः नय बोध्य नकारेण अप्राप्त इत्यस्य नय तत्पुरुष समासः, तदा प्रिशोदरादित्वात् नयः नलोपाभावः कल्पनीयः। यद्वा लाघवानुरोधेन निषेधार्थकः अनुबंध विनिर्मुक्तः न शब्दोपि वर्तते। अनेन न शब्देन साकम् अप्राप्त इत्यस्य सुप्सुपा इति सूत्रेण समासः। अत्र नय इति सूत्रेण न समासः, अपितु सुप्सुपा इति सूत्रेण समासः। तथा सति अत्र नलोपस्य अभावः प्रिशोदरादित्वात् न कल्पनीयः भवति। अस्मिन् पक्षे तु गौरवमस्ति, यतोहि नाप्राप्त शब्दस्य प्रिशोदरादि गणे पाठः कल्पनीयः। अस्मिन् पक्षे नकारस्य लोपः एव न प्राप्तः, न लोपो नयः इति सूत्रेण, अतः नाप्राप्त इति रूपसिद्ध्यर्थम् अत्र प्रिशोदरादित्वात् नयः नकारस्य लोपाभावः न कल्पनीयः। तर्हि उभयथापि समासः कर्तुं शक्यते। न अप्राप्तः न प्राप्तः, एवं खलु? तस्मिन् न प्राप्ते, तर्हि येन न प्राप्ते यो विधि आरभ्यते सः तस्य बाधकः। यदा निषेधस्य निषेधः क्रियते तदा द्वितीयेन निषेधेन प्रथम निषेधस्य प्रतियोगी यः भवति सः बोध्यते। यथा घटः नास्ति इति न, घटः नास्ति इति न इत्युक्ते घटः अस्ति। तर्हि अत्र
घटः नास्ति इत्युक्ते घटाभावः, पुनः द्वितीयेन नया घटाभावस्य अभावः बोधितः, तर्हि प्रथमाभावस्य यः प्रतियोगी तस्य सत्वम् आयाति, एवं खलु। तर्हि यत्र नयार्थद्वयस्योपादानं नयद्वयस्य वा उपादानं वर्तते, तत्र प्रकृत्यर्थस्य सत्वं तु भवत्येव। तर्हि इदानीं प्रकृत्यर्थस्य सत्व बोधनाय नयद्वयरहित शब्दस्यैव प्रयोगः करणीयः आसीत्। येन प्राप्ते यो विधि आरभ्यते स तस्य बाधको भवति, एवं खलु। तर्हि इदानीं प्राप्त्यर्थस्यैव बोधः चिकीर्षितः वर्तते चेत् नयद्वयस्य उपादानं कृत्वा अत्र प्राप्त्यर्थस्य बोधः कथं चिकीर्षितः? तर्हि उच्यते शब्दाधिक्यात् अर्थाधिक्यम्। प्राप्ति पदार्थे नयद्वयेन दार्ढ्यं बोध्यते। दार्ढ्यम् इत्युक्ते आवश्यकत्वं बोध्यते। यथा घटः नास्ति इति न भवन्तः उक्तवन्तः खलु, आवश्यं वर्तते। तर्हि इदानीं घटसत्वं यदि बोधनीयं चेत् घटः अस्ति, एतावत् पर्यन्तं घटः नास्ति इति न, अपितु आवश्यम् अस्ति। घट सत्वे यदि आवश्यकत्वं बोधनीयं चेत् नयद्वयस्य उपादानं क्रियते। तर्हि अत्र प्राप्ति पदार्थे आवश्यकत्वं बोधनीयम् अस्ति, अतः परिभाषायां नयद्वयस्योपादानं कृतं। तेन नाप्राप्त इत्यस्य आवश्यक प्राप्तिः अयमर्थः लभ्यते। आवश्यकत्वञ्च व्यापकत्वरूपम्। आवश्यक प्राप्तिः इत्युक्ते आवश्यकत्वञ्च व्यापकत्वरूपम् इति अग्रे अहं वक्ष्यामि। तर्हि येन नाप्राप्ते इत्यस्य अर्थः यत् कर्तृकावश्य प्राप्तौ यः विधिः आरभ्यते स तस्य बाधकः भवति इति परिभाषायाः सामान्यः अर्थः। येन नाप्राप्ते इत्यस्य अर्थः, येन इत्यत्र कर्तरि तृतीया अस्ति, यत् कर्तृक नयद्वयेन प्राप्ति पदार्थे आवश्यकत्वम् उक्तं भवति, अतः यत् कर्तृकावश्य प्राप्तौ यः विधिः आरभ्यते सः विधिः तस्य बाधकः भवति। तर्हि अत्र परिभाषायाः यत् स्वरूपम् अस्ति, येन नाप्राप्ते यो विधि आरभ्यते सः तस्य बाधकः भवति। तर्हि येन नाप्राप्ते यो विधि आरभ्यते, अत्र नयद्वयेन प्राप्ति पदार्थगतावश्यकत्वम् उक्तं वर्तते। आवश्यकत्वञ्च व्यापकत्वमेव। तर्हि परिभाषाक्षरैः व्यापकत्वं कुत्र लभ्यते? प्राप्तौ। आवश्यकत्वञ्च व्यापकत्वमेव। तर्हि प्राप्ति पदार्थगत व्यापकत्वं लब्धं वर्तते। किन्तु तदुत्तर ग्रंथेन यदि अस्याः परिभाषायाः ग्रंथकृता अर्थः यदि उच्यते, तदा धर्मे व्यापकत्वं बोधितम्। विशेष शास्त्रोद्देश्य विशेष धर्मावच्छिन्न वृत्तिः यः सामान्य धर्मः तद्धर्मावच्छिन्नोद्देश्यताक शास्त्रस्य विशेष धर्मावच्छिन्नोद्देश्यताक शास्त्रेण बाधः। अच्छा, हाँ, अस्तु, एकं बोधयामि।
मूल में प्राप्ति में व्यापकत्व बोधित है, ये होमवर्क है, करके आना है। लेकिन जब इसी के आगे मूल ग्रंथ तो वहां सामान्य का अर्थ है व्यापक, तो व्यापकत्व धर्म में बोधित है। स्वयं ग्रंथकार जब इस परिभाषा का अर्थ कर रहे हैं तो विशेष शास्त्रोद्देश्य विशेष धर्मावच्छिन्न, विशेष धर्म का अर्थ है व्याप्य धर्म, सामान्य धर्म का अर्थ है व्यापक धर्म। तो व्यापकत्व किसमें बोधित है? धर्म में व्यापकत्व बोधित है। लेकिन परिभाषाक्षर से किसमें व्यापकत्व बोधित हुआ? प्राप्ति तो धर्म नहीं है, प्राप्ति धर्म नहीं है। जब समन्वय करते हैं तो धात्वयव हत्व जो है वो विशेष धर्म होता है, हत्व जो है वो सामान्य धर्म होता है। माने हत्व व्यापक धर्म है, धात्वयव हत्व जो है वो व्याप्य धर्म है। तो धात्वयव हत्व हत्व ये सब प्राप्ति नहीं है। परिभाषाक्षरैः प्राप्तौ व्यापकत्वं लभ्यते, किंतु अर्थ प्रदर्शन वेलायां तु धर्मे व्यापकत्वं बोधितम्। कुतः? नूनं संभवति भो, प्राप्तेः व्यापकत्वं नूनं संभवति इत्युक्ते यत्र यत्र वृद्धिरेचि इत्यस्य प्राप्तिः अस्ति तत्र तत्र आद्गुणः इत्यस्य प्राप्तिः वर्तते न वा? प्राप्तिः इत्युक्ते कः? प्राप्ति पदार्थः कः? उद्देश्यतावच्छेदक संबंधाक्रांति, उद्देश्यतावच्छेदकाक्रांति ही प्राप्ति। उद्देश्यतावच्छेदक की आक्रांति है तो प्राप्ति। चक्री अत्र इको यणचि इत्यस्य प्राप्ति अस्ति न वा? उद्देश्यतावच्छेदकम अजव्यवहित पूर्वत्व विशिष्ट इक्त्वम, चक्री अत्र अजव्यवहित पूर्वत्व विशिष्ट इक्त्वम वर्तते, अतः इको यणचि इत्यस्य प्राप्ति। तर्हि प्राप्ति पदार्थ क्रिया इत्युक्ते न उद्देश्यतावच्छेदकाक्रांति ही प्राप्ति। उद्देश्यतावच्छेदकाक्रांतेः व्यापकत्वं वक्तुं न शक्यते, शक्यते। अतः प्राप्तेः अपि व्यापकत्वं वक्तुं शक्यते। श्वः अहं प्राप्ति प्रवृत्त्योर्मध्ये भेदं वक्ष्यामि। इदानीम् आपाततः इत्युक्ते स्थूल दृष्ट्या ग्रंथयोर यह भेदः वर्तते, परिभाषया प्राप्तौ व्यापकत्वं लभ्यते, अर्थ प्रदर्शन वेलायां धर्मे व्यापकत्वम् अस्ति, तस्य तात्पर्यं किम् अस्ति इति एतत् सर्वं श्वः अहं निवेदयिष्यामि। अतः शान्ति मंत्रेण पाठस्य समाप्तिं कुर्वन्तु। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्। श्रीरामकृष्णार्पणमस्तु। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपां शारदां प्रणमाम्यहम्। शारदा